तस्य सूत्रस्य सर्वाणि उदाहरणानि अस्माभिः ज्ञातानि, सूत्रार्थः ज्ञातः, उदाहरणं ज्ञातम्, उदाहरणस्य व्याकरण प्रक्रिया अपि अस्माभिः अधीता। इदानीं प्रतिवारं समासस्य अध्ययनात् तद्धितस्य विषयः विस्मृतः भवति अस्माकं, किन्तु तथा समीचीनं नास्ति। अतः अद्य तद्धित प्रकरणम् अध्येष्यामहे। टुडे वी विल स्टडी दि तद्धित प्रकरण। तद्धित प्रकरणे अस्माभिः किं किं पठितं स्मरन्ति वा? तद्धित प्रकरणे आद्यं सूत्रं किं पठितम् अस्माभिः स्मरन्ति वा? वदामि, एकवारं पुनरावृत्तिः भवति। रिविजन एकवारं कुर्मः, आवृत्तिं कुर्मः। समर्थानां प्रथमाद्वा इति सूत्रं पठितम् अस्माभिः। अश्वपत्यादिभ्यस्य अधिकार सूत्रं पठितम् अस्माभिः। समर्थानां प्रथमाद्वा प्राग्दीव्यतोण अश्वपत्यादिभ्यश्च तद्धितेष्वचामादेः इति च इत्यादित्यादित्यपत्युत्तरपदान्यः इति सूत्रं पठितं। पुनः उत्सादिभ्योञ् इति सूत्रपर्यन्तं पठितं। नाम इति अपत्यादि विकारान्तार्थ साधारणाः प्रत्ययाः। तस्य विकारः इति सूत्रात् पूर्वं ये विशिष्टाः अर्थाः, तत्र जातः तत्र भवः तस्य अपत्यम् इत्येवमादयः ये अर्थाः, तेषु अर्थेषु सामान्य प्रत्ययाः ये सन्ति, कामन्, ते प्रत्ययाः एते सन्ति। इदानीम् अपत्याधिकार प्रकरणम् आरभ्यते अस्माभिः। किं प्रकरणम् आरभ्यते अस्माभिः? अपत्याधिकार प्रकरणम्। अपत्याधिकार प्रकरणं नाम तस्य अपत्यम् इति सूत्रम्। किं सूत्रं वर्तते? तस्य अपत्यम्। तस्य अपत्यम् इत्यस्मिन् अर्थे ये प्रत्ययाः भवन्ति, तेषां प्रत्ययानाम् अग्रे विधानं भविष्यति। तर्हि अपत्यमपि बहुविधमस्ति। अपत्यमपि बहुविधमस्ति। बहुविधं नाम त्रिविधं वर्तते अपत्यम्। एकं तु सामान्यम् अपत्यं वर्तते। सामान्यम् अपत्यं नाम पुत्रः पितुः अपत्यं वर्तते, प्रथमम् अपत्यम्। द्वितीयम् अपत्यं भवति गोत्रापत्यम्। गोत्रापत्यं नाम पुत्रस्य पुत्रः। तृतीयम् अपत्यं भवति युवापत्यम्। पुत्रस्य पुत्रस्य पुत्रः। आहत्य चत्वारः जाताः। आदौ पिता स्वयं वर्तते, प्रथमः फर्स्ट जनरेशन। द्वितीयं वर्तते अपत्यं तस्य, तृतीयं वर्तते गोत्रापत्यं पौत्रः, चतुर्थं वर्तते युवापत्यं प्रपौत्रः। सेल्फ, सन, ग्रैंडसन, ग्रैंड ग्रैंडसन। प्रथमं किम्? प्रथमं किं? सामान्य अपत्यम् इस् फर्स्ट वन। न, सामान्यम् अपत्यं न। प्रथमं पिता वर्तते स्वयं, तद् अपत्यं तु नास्ति। I am talking about generations. We are covering here 4 generations. Yes. The first is self, means father. Anantaram dvitiyam apatyam vartate putrah. पुत्रः द्वितीयम् अपत्यं नास्ति, प्रथममेव अस्ति। किन्तु अहं पीढ़ी दृष्ट्या वदामि, जनरेशन तद्दृष्ट्या वदामि अहम्।
तर्हि पिता वर्तते, पुत्रः वर्तते, पुत्रस्य पुत्रः गोत्रापत्यं, पुत्रस्य पुत्रस्य पुत्रः युवापत्यम्। एवं चत्वारः जनाः आगच्छन्ति, 4 जनरेशन्स। तर्हि अपत्यं कतिविधम् आगतं? त्रिविधम् इति आगतम्। एकं तु साक्षात् अपत्यं वर्तते, फर्स्ट जनरेशन साक्षात् अपत्यं। गोत्रापत्यं सेकेंड जनरेशन। सेकेंड जनरेशन दृष्ट्या पश्यामश्चेत् साक्षात् अपत्यं सेकेंड जनरेशन खलु, एवमेव खलु? साक्षात् अपत्यं फर्स्ट जनरेशन न न, इदानीं अहं भाषणं करोमि मम मित्रेण सह। अहं स्वपुत्रस्य विषये किं वदिष्यामि? वी आर द फर्स्ट जनरेशन ऑफ माय सन इज सेकेंड जनरेशन इत्येव खलु वदिष्यामि। आम्। तर्हि जनरेशन दृष्ट्या पुत्रः द्वितीयः, किन्तु इदानीं व्याकरण दृष्ट्या अपत्यं प्रथमं वर्तते। अनन्तरम् अपत्यस्य अपत्यं गोत्रापत्यम् इत्युच्यते, नाम थर्ड जनरेशन। अपत्यस्य अपत्यस्य अपत्यं युवापत्यम् इत्युच्यते, युवा फोर्थ जनरेशन इत्यर्थः, इंक्लूडिंग माई सेल्फ, इंक्लूडिंग सेल्फ। अवगतम्? एवं तर्हि इदानीम् अपत्याधिकार प्रकरणम् इति यदस्माभिः अध्येष्यते, इदानीम् अस्मिन् अपत्याधिकार प्रकरणे त्रिविधं यदपत्यं वर्तते तेषु अर्थेषु प्रत्ययाः भवन्ति। तर्हि कुत्र साक्षात् अपत्यार्थे प्रत्ययः भवति, कुत्र गोत्रापत्यार्थे भवति, कुत्र युवापत्यार्थे भवति, तद् सूत्रकारः स्वयं वदिष्यति। किम् अवगतम्? आम् महोदय। अपत्यं त्रिविधं वर्तते, त्रिविधाः अपत्यार्थक प्रत्ययाः अस्मिन् प्रकरणे पठिताः। तर्हि अपत्यं साक्षात् वा भवतु, अपत्यं गोत्रापत्यं वा भवतु, युवापत्यं वा भवतु, किन्तु सर्वाणि अपत्यानि सन्ति। दिस इज द कॉमन, दीज ऑल आर जनरेशन्स, सर्वाणि अपत्यान्येव सन्ति खलु। पुत्रस्य पुत्रः वा भवतु, साक्षात् पुत्रः वा भवतु, पुत्रस्य पुत्रस्य पुत्रः वा भवतु, सर्वाणि अपत्यान्येव सन्ति। महोदय रिकॉर्डिंग अस्ति वा? रिकॉर्डिंग, डिड यू टर्न ऑन द रिकॉर्डिंग? आगच्छति, तद् दर्शयामि। ओके। तर्हि एतावता किं जातम् इदानीम्? एतावता किं जातम्? अपत्यार्थकाः ये प्रत्ययाः, अपत्यार्थः त्रिविधः अस्ति व्याकरणशास्त्रे। इदानीं त्रिविधम् अपत्यं स्वीकृतम् अस्ति पाणिनिना। तर्हि त्रिविधमपि अपत्यं, त्रिविधेष्वपि अपत्यार्थेषु ये प्रत्ययाः विहिताः तेषाम् अस्मिन् प्रकरणे ग्रहणम् अस्ति इति कृत्वा अस्य प्रकरणस्य नाम वर्तते अथ अपत्याधिकार प्रकरणम्। तर्हि कुत्र साक्षात् अपत्यस्य विषये चर्चा अस्ति, कुत्र गोत्रापत्य विषये चर्चा अस्ति, कुत्र युवापत्य विषये चर्चा अस्ति, तद् सूत्रात् पूर्वमेव ज्ञास्यते अथवा सूत्रे एव वदिष्यति सूत्रकारः। अयम् अपत्यार्थकः प्रत्ययः गोत्रापत्ये भवति, अयम् अपत्यार्थकः प्रत्ययः युवापत्यार्थे भवति, अयम् अपत्यार्थकः प्रत्ययः सामान्यापत्यार्थे भवति इति सूत्रकारः सूचयिष्यति। अवगतम्? किन्तु एतानि सर्वाणि अपत्यान्येव सन्ति, अतः अस्य प्रकरणस्य नाम स्थापितम् अपत्यार्थ प्रकरणम् इति। अपत्य शब्दस्यापि बहु गभीरः अर्थः वर्तते। अपत्य शब्दस्य गभीरः अर्थः वर्तते। कथं भोः गभीरः अर्थः अस्ति इति उच्यते? कः सः गभीरः अर्थः? इति चेत् अपत्यार्थः, अपत्यम् इत्यर्थस्य गांभीर्यं बहु वर्तते।
कथं वर्तते इति चेत् यदा प्रसङ्गः आगमिष्यति तदा वदिष्यामि। बुद्धौ स्थापयन्तु तदानीं वदिष्यामि अपत्यम् इत्यस्य कः अर्थः इति। आं महोदय। तर्हि आरभामहे इदानीम् आद्यं सूत्रं वर्तते अत्र। किं तत् सूत्रम् इति पश्यामः। किं पृच्छति अत्र कथं स्थापयामि। अभ्यां नैस्नयौ भवनात् इति पदविभागः त्रिपदात्मकं सूत्रं। स्त्री पुंसाभ्याम् इति पंचमी विभक्ति द्विवचनं। नैस्नयौ इति प्रथमा द्विवचनं। भवनात् इति पंचमी विभक्ति एकवचनम्। इदानीं कौमुद्यां यः अर्थः दत्तः अस्ति सः पठ्यते। धान्यानां भवने इत्यतः प्रागर्थेषु स्त्री पुंसाभ्यां क्रमान् नैस्नयौ स्तः। स्त्रैणः पौंस्नः वत्यर्थे न स्त्री पुंवच्च इति ज्ञापकात् स्त्रीवत् पुंवत्। इदानीं पश्यन्तु, सर्वेपि पश्यन्ति खलु सूत्रार्थः कः दत्तः अस्ति? आम्। तर्हि पश्यन्तु ध्यानेन। इदं सूत्रं वर्तते विधिसूत्रम्। सूत्राणि षड्विधानि भवन्ति, तत्र इदं विधिसूत्रं भवति। विधिसूत्रम्। तर्हि अनेन सूत्रेण नै प्रत्ययः विधीयते, स्नै प्रत्ययः विधीयते। पश्यन्तु, द्वौ प्रत्ययौ स्तः। नै इति कश्चित् प्रत्ययः, स्नै इति कश्चित् प्रत्ययः। स्त्री इति प्रातिपदिकात् नै इति प्रत्ययः प्रवर्तते। पुंस इति प्रातिपदिकात् स्नै प्रत्ययः प्रवर्तते। पुंस इत्युक्ते पुम् इति प्रातिपदिकम्। स्त्री इति प्रातिपदिकात् नै प्रत्ययः, नै। पुम् इति प्रातिपदिकात् स्नै। कस्मिन् अर्थे भोः इति चेत् धान्यानां भवने क्षेत्रे खञ् इति एकं सूत्रं वर्तते। कुत्र वर्तते इदं सूत्रम् इति चेत् पंचमाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रम् अस्ति इदम्। स्त्री पुंसाभ्यां नैस्नयो भवनात् इति सूत्रसङ्ख्यां पश्यन्तु, तत्रैव सूत्रसङ्ख्या दत्ता अस्ति।
चतुर्थाध्यायः प्रथमपादः 87तमं सूत्रम्। चतुर्थाध्यायः प्रथमः पादः 87तमं सूत्रम् 87th फार्मुला प्रथमपादस्य चतुर्थाध्यायस्य किं सूत्रम्? स्त्री पुंसाभ्याम् इत्यादि सूत्रम्। धान्यानां भवने क्षेत्रे खञ् इति सूत्रं कुत्र वर्तते इति चेत् पंचमाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रम्। तत्र पर्यन्तं भवनात् भवनात् इत्यत्र पंचमी वर्तते। अवधिः इत्यस्मिन् अर्थे पंचमी वर्तते अत्र। अवधि नाम अंतवरकु। तर्हि इदानीं पश्यन्तु, स्त्री इति प्रातिपदिकात् नै प्रत्ययः प्रवर्तते। धान्यानां भवने क्षेत्रे खञ् इति सूत्रात् पूर्वं पूर्वं ये अर्थाः उक्ताः तेषु अर्थेषु पुम् इति प्रातिपदिकात् स्नै इति प्रत्ययः प्रवर्तते। धान्यानां भवने क्षेत्रे खञ् इति सूत्रात् पूर्वं पूर्वं ये अर्थाः उक्ताः तेषु अर्थेषु। अवगतम्? कोऽपि सन्देहः अस्ति वा? महोदय, धान्यानां भवने क्षेत्रे पञ्चमे अध्याये अस्ति खलु? भवनात् means it starts from भवनात्। भवनात् इत्युक्ते अत्र भवनात् इत्युक्ते भवनं बिल्डिंग इति न। धान्यानां भवने क्षेत्रे खञ् इति सूत्रे भवनम् इति पदम् अस्ति खलु? तस्य निर्देशः भवनात् इत्यत्र भवन शब्देन वर्तते। No, my question is like this three pumsabhyam, this sutra, this comes before. Then धान्यानां भवने क्षेत्रे that comes afterwards. न इदानीं मया सूत्रसंख्या उक्ता खलु। स्त्री पुंसाभ्याम् इति सूत्रस्य संख्यां पश्यन्तु। 4187। धान्यानां भवने क्षेत्रे खञ् इति 521। ओके, अवगतम्? तत्र पर्यन्तमस्ति, तत्र पर्यन्तमस्ति। तर्हि इदानीम् अर्थः स्पष्टः अस्ति, कोऽपि सन्देहः नास्ति। नाम धान्यानां भवने क्षेत्रे खञ् इति सूत्रात् पूर्वं ये अर्थाः उक्ताः, तस्य अपत्यम् इति वा भवतु, तत्र जातः इति वा भवतु, तत्र भवः इति वा भवतु, सर्वेषु अर्थेषु स्त्रियाः अपत्यं स्त्रैणः, स्त्रियां जातः स्त्रैणः, स्त्रियां भवः स्त्रैणः, एवं यावन्तः अर्थाः सन्ति, विशिष्टाः अर्थाः निर्दिष्टाः सन्ति, तेषु तेषु अर्थेषु नै प्रत्ययः प्रवर्तते। स्त्री इति प्रातिपदिकात्, पुम् इति प्रातिपदिकात् स्नै प्रत्ययः प्रवर्तते। अर्थः स्पष्टः इति अहं मन्ये। उदाहरणानि पश्यन्तु। उदाहरणात् पूर्वम् अन्यः विचारः अस्ति कश्चित्। धान्यानां भवने क्षेत्रे खञ् इति सूत्रात् पूर्वं पूर्वं ये अर्थाः तेषु अर्थेषु नै प्रत्ययः प्रवर्तते। स्त्री इति प्रातिपदिकात् पुम् इति प्रातिपदिकात् स्नै प्रत्ययः प्रवर्तते इत्युक्तं। तर्हि एकः प्रयोगः वर्तते, स्त्रिया तुल्यः स्त्रीवत्, पुंसा तुल्यः पुंवत्। अवगच्छन्ति? एज अथवा लाइक इत्यस्मिन् अर्थे वति इति प्रत्ययः विधीयते। आङ्ग्लभाषायाम् एज अथवा लाइक इति खलु वदामः वयं। ही इज लाइक हिम, सः तद्वत् वर्तते। देवदत्ता इज लाइक यज्ञदत्ता, देवदत्तः यज्ञदत्तवत् अस्ति। किं भोः, अवगच्छन्ति? आमाचार्य। तर्हि
वति इति कश्चित् प्रत्ययः अस्ति। कस्मिन् अर्थे प्रवर्तते अयं वति इति प्रत्ययः? तेन तुल्यम् इत्यस्मिन् अर्थे प्रवर्तते, उसके समान, అతనితో సమానంగా లేదా అతనిలాగా इत्यस्मिन् अर्थे वति इति प्रत्ययः प्रवर्तते। अयं प्रत्ययः अपि धान्यानां भवने भवनात् पूर्वः वर्तते। अयं प्रत्ययः अपि सूत्रेण किम् उक्तम् इदानीमेव? भवनात् पूर्वं पूर्वं स्त्री इति प्रातिपदिकात् नै प्रत्ययः, पुम् इति प्रातिपदिकात् स्नै प्रत्ययः प्रवर्तते इति सूत्रेण उक्तम् इदानीं। तर्हि वति तेन तुल्यं क्रिया इत्यपि कश्चित् अर्थः अस्ति। यथा तत्र जातः इति कश्चित् अर्थः वर्तते, तत्र भवः इति कश्चित् अर्थः वर्तते, तस्य अपत्यम् इति कश्चित् अर्थः वर्तते, तद्वदेव तेन तुल्यम् इत्यपि कश्चित् अर्थः अस्ति खलु, a particular meaning. This formula is also carrying a particular meaning. This formula is also mentioning a particular meaning. तेन तुल्यम, तत्र जातः तत्र भवः इतिवत् तेन तुल्यम। तर्हि स्त्रिया तुल्यः अत्रापि नै प्रत्ययः भवेत्। पुंसा तुल्यः अत्रापि स्नै प्रत्ययः भवेत्, किन्तु पुंवत् इति प्रयोगः अस्ति लोके, स्त्रीवत् इति प्रयोगः अस्ति। नै प्रत्ययः स्नै प्रत्ययः वा नास्ति तत्र, अपितु वति इति प्रत्ययः दृश्यते तत्र। कथम्? प्रश्नः अवगतो वा न वा? आमाचार्य। समाधानं वर्तते, तेन तुल्यम् इत्यस्मिन् अर्थे तु इमौ प्रत्ययौ न प्रवर्तेते। These two suffixes are not done. किमर्थम् इति चेत् वति तेन तुल्यम् इत्यस्मिन् अर्थे तु इमौ प्रत्ययौ न प्रवर्तेते। तत्र यः प्रत्ययः निर्दिष्टः स एव भविष्यति। कः प्रत्ययः? वति इति प्रत्ययः। किं प्रमाणम् अत्र? सूत्रकारस्य प्रयोगः एव प्रमाणम्। येन सूत्रकारेण स्त्री पुंसाभ्यां नैस्नयौ भवनात् इति सूत्रं विहितम्, येन सूत्रकारेण अयं नियमः कृतः, इदं विधानं कृतम्। The Sutrakara who constituted this formula, he himself has used the word pumvat. According to his constitution, he would not use this word pumvat, but he has सूत्रम वर्तते स्त्री पुंवच्चा इति सूत्रम। एकं सूत्रमस्ति अष्टाध्याय्यां कुत्रापि। तर्हि स्त्री पुंवच्चा, पुंवत् इति शब्दः कथं प्रयुक्तः सूत्रकारेण? पौंस्नः इति वदेत्, स्नै प्रत्ययः करणीयः खलु। तेन तुल्यम् इति अर्थः भवनात् पूर्वं वर्तते। तर्हि स्नै प्रत्ययः करणीयः सूत्रकारेण, किन्तु सूत्रकारेण किं प्रयुक्तम्? स्त्री पुंवत् इति प्रयुक्तम्, स्त्री पुंवच्चा। अतः तेन तुल्यम् इत्यर्थे तु इमौ प्रत्ययौ न प्रवर्तेते। तदेव उक्तमस्ति। पश्यन्तु अत्र धान्यानां भवने इत्यतः प्रागर्थेषु स्त्री पुंसाभ्यां क्रमान्नै स्नयौ स्तः। क्रमात् नाम स्त्री इति प्रातिपदिकात् नै प्रत्ययः, पुम् इति प्रातिपदिकात् स्नै प्रत्ययः। क्रमान्नै स्नयौ स्तः, सीरियल वाइज। स्त्रैणः पौंस्नः,
स्त्रियाः अपत्यं स्त्रियां जातः स्त्रियां जातः स्त्रियां भवः एवं बहुविधाः अर्थाः सन्ति। एतेषु सर्वेषु अर्थेषु नाम भवनात् प्राग् ये अर्थाः सन्ति तेषु अर्थेषु नै प्रत्ययः भवति। स्त्रैणः इति रूपं। प्रक्रियाम् अग्रे पश्यामः। प्रक्रिया दत्ता अस्ति वा अनेन? स्त्रैणः इत्यस्य प्रक्रिया दत्ता अस्ति खलु? अत्रैव दत्ता अस्ति, पश्यन्तु अधः। प्रक्रियां पश्यामः। स्त्रैणः पौंस्नः पुंसः अपत्यम् पुंसी जातः पुंसी भवः एवं ये अर्थाः सन्ति भवनात् पूर्वं तेषु तेषु अर्थेषु पौंस्नः इति रूपं भवति। वत्यर्थेन वतिः वतिः नाम तेन तुल्यम् इत्यस्मिन् अर्थे तु इमौ प्रत्ययौ न भवतः। किं प्रमाणम् इति चेत् वदति स्त्री पुंवच्च इति ज्ञापकात्। ड्यू टू दिस हिंटिंग, हिंट ज्ञापकम् इत्युक्ते हिंट भवति, संकेतः भवति सः कश्चित्। येन सूत्रकारेण भवनात् इति सूत्रं प्रणीतं तेनैव सूत्रकारेण पुंवत् इति शब्दः प्रयुक्तः। अनेन किं ज्ञायते? वति इति प्रत्ययः यस्मिन् अर्थे प्रवर्तते, कस्मिन् अर्थे? तेन तुल्यं। तस्मिन् अर्थे तु नै प्रत्ययः वा स्नै प्रत्ययः वा न भवति इति ज्ञापकात्। स्त्रीवत् पुंवत्, स्त्रिया तुल्यः स्त्रीवत्, पुंसा तुल्यः पुंवत् भवतु। अग्रे प्रथमावृत्ति ఒకసారి తెలుగులో చెప్తారా? कस्मिन् विषये कुत्र सन्देहः कुत्र अस्ति? नाम कुत्र भवत्याः स्पष्टता कुत्र नास्ति? एकवारं पश्यतु। वदतु वदतु। సరిగ్గా అర్థం కాలా ఇది స్త్రీ పుంసాభ్యాం అంటే సూత్రమేవ నావగతం వా పూర్ణం? అవును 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 మహోదయ. స్త్రీ మరియు పుం అనే ప్రాతిపదికాలకు ఈ రెండు ప్రత్యయాలు జరుగుతాయి అన్నమాట. రెండు ప్రత్యయాలు విధించబడ్డాయి. స్త్రీ అనే ప్రాతిపదికం యద్వర్తతే, స్త్రీ అనే ప్రాతిపదికం ఏదైతుందో దాంతో నై అనే ప్రత్యయం అవుతుంది. పుం అనే ప్రాతిపదికం ఏదైతుందో దాంతో స్నై అనే ప్రత్యయం అవుతుంది అన్నమాట. ఇక్కడ వరకు అంటే ధాన్యానాం భవనే క్షేత్రే ఖై అని ఒక సూత్రం ఉంది. ఆ సూత్రానికి ముందు ముందు విశిష్టమైన అర్థాలు ఏవేవైతే నిర్దేశించబడ్డాయో, ఎటువంటివంటే తస్య అపత్యం తత్ర జాతః తత్ర భవః, ఇటువంటి అర్థబోధకమైన సూత్రాలు చాలా ఉన్నాయి. ఇప్పుడు స్త్రీ పుంసకిను ధాన్యానాం భవనేకి సంబంధం ఏంటి? ఈ ధాన్యానాం ఎందుకు వచ్చింది? స్త్రీ పుంసం అపత్యం దీనిలో వెళ్తున్నప్పుడు సమీచీనः ప్రశ్నः इति वदन्ति इत्युक्ते सर्वेषामपि अयं प्रश्नः अस्ति वा? तत्र किमर्थम् एतत् द्वयोः मध्ये सम्बन्धः अस्ति? मया तु प्रश्नः एव न अवगतम्। न इदानीं सा किं पृच्छति इत्युक्ते स्त्री पुंसाभ्याम् इति यत् सूत्रं वर्तते, अनेन सूत्रेण धान्यानां भवने इति सूत्रस्य कः सम्बन्धः? तस्य सूत्रस्य चर्चा अस्मिन् सूत्रे किमर्थम् आगता इति सा पृच्छति। तर्हि समाधानम् एवमस्ति। भवत्या एकं सूत्रं पूर्वं पठितं खलु, समर्थानां प्रथमाद्वा। तदनन्तरम् अन्यदेकं सूत्रं पठितं, प्राग्दीव्यतोण् इति पठितं खलु। ప్రాగ్దీవ్యతోన్ అనే సూత్రంలో దీవ్యత్ అనే నిర్దేశం ఉంది కదా, ఒక పదం వాడాడు కదా పాణిని. అది ఏ సూత్రానికి సంబంధించింది? తేన దీవ్యతి ఖనతి జయతి జితం అనే సూత్రానికి సంబంధించింది కదా. అయితే అక్కడ ఎలానైతే అత్ర అన్ ప్రత్యయమేవ తత్ర प्राग्दीव्यति इति अर्थेषु समर्थः एतत् सर्वं तत्र अन् प्रत्यये एव तत्र आगच्छति, परन्तु न किन्तु स्त्री इति प्रातिपदिकात् अणं प्रबाध्य नै प्रत्ययः कृतः इदानीं। पुं इति प्रातिपदिकात् अणं प्रबाध्य स्नै कृतः इदानीं।
एतत् समीचीनं, परन्तु धान्यविषये किमर्थम् आगच्छति अत्र, एतदेव प्रश्नः। तर्हि वदामि वदामि भोः, धान्यविषये किमपि नास्ति. ధాన్యవిషయే సహ అవధిం సూచయతి. అవధి అంటే అంతవరకు అని చెప్తున్నాడు. తత్ర పర్యంతం ఇది సూచయతి. व्याप्ति अस्तु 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 किमपि नास्ति तत्र. भवनात् धान्यानां भवने क्षेत्रे खञ् इति सूत्रम् अस्ति खलु. तस्मिन् सूत्रे भवने इति पदम् अस्ति. ओके ओके. तर्हि भवनात् पूर्वं, भवनात् नाम भवनात् पूर्वं पूर्वम् इत्यर्थः. भवनात् पूर्वं पूर्वं नाम భవన అనే పదఘటితమైన సూత్రం ఏదైతుందో దానికంటే ముందు ముందు. భవనాత్ ఇతి పదఘటితం యత్ సూత్రం తస్మాత్ పూర్వం పూర్వం ఇతి సూచనార్థం భవనాత్ ఇతి పదం ప్రాయుంక్త అత్ర సూత్రకారः. అవగతం? అంటే ఇదాनीं किं वदति सूत्रकारः इति चेत् धान्यानां भवने क्षेत्रे खञ् इति यत् सूत्रं वर्तते तस्मात् सूत्रात् पूर्वं पूर्वं ये अर्थविशेषाः सन्ति. अर्थविशेषाः नाम तत्र जातः, तत्र भवः, तस्य अपत्यम्, एवं बहुविधाः ये अर्थाः सन्ति तेषु अर्थेषु भवनात् पूर्वं पूर्वं ये अर्थाः सन्ति. अवगतम्? तस्य सूचनार्थम् अत्र इदं पदं प्रयुक्तं सूत्रकारेण भवनात् इति. ఎక్కడ దాకా ఉన్నాయి అవి? అంటే పూర్వం పూర్వం అంటే మొత్తం అంతా అదే తీసుకోవాలా? ఓహో अतः इदानीं मया संख्या उक्ता खलु. धान्य स्त्री पुंसाभ्यां नैस्नयो भवनात् इति सूत्रसंख्यां पश्यन्तु. ओके. इदानीं धान्यानां भवने क्षेत्रे खञ् इति सूत्रसंख्यां लिखन्तु. अहं वदामि 5.2.1. तर्हि तस्मात् पूर्वं पूर्वं धान्यानां भवने क्षेत्रे खञ् इति सूत्रात् पूर्वं पूर्वं అంటే స్త్రీ పుంసాభ్యాం నైస్నయో భవనాత్ ఈ సూత్రం మొదలుకొని ఇదం సూత్రం ఆరభ్య. కిం సూత్రం? స్త్రీ పుంసాభ్యాం నైస్నయో భవనాత్ ఇది సూత్రం ఆరభ్య ధాన్యానాం భవనే క్షేత్రే ఖञ् इति सूत्रात् पूर्वं पूर्वं ये अर्थाः निर्दिष्टाः. अर्थाः इत्युक्ते कीदृशाः भवन्ति इति मया प्रथमपाठे सूचितं खलु भवतां कृते. अस्मिन् तद्धित प्रकरणे बहवः तादृशाः बहूनि तादृशी सूत्राणि सन्ति यैः सूत्रैः अर्थः निर्दिश्यते. यथा तस्य विकारः, तस्य अपत्यं, तत्र जातः, तत्र भवः, रक्षति, चरति, एवं बहुविधा अर्थाः सन्ति. अवगतम्? तेषु अर्थेषु नाम केषु अर्थेषु कुत्र पर्यन्तम् अर्थाः स्वीकार्याः इति सूचनार्थं सूत्रकारेण भवनात् इति पदं स्थापितं. नाम धान्यानां भवने क्षेत्रे खञ् इति सूत्रात् पूर्वं पूर्वम्. అర్థమైందా? అంటే ఆ సూత్రానికి ముందు ముందు ఏవైతే అర్థాలు ఉన్నాయో ఆ అన్ని అర్థాల్లో ఈ రెండు ప్రత్యయాలే అవుతాయి అన్నమాట. స్త్రీ అనే ప్రాతిపదికంచే నై ప్రత్యయం, పుం అనే ప్రాతిపదికంచే స్నై ప్రత్యయం అవుతుంది. ఓకే. अत्र एतदेव बहु मुख्यमस्ति खलु जि? महोदय एकः प्रश्नः अस्ति. अत्र स्त्री पुंस्ताभ्याम् इति तस्य अर्थः केवल स्त्री इति प्रातिपदिकं पुम् इति प्रातिपदिकम् अथवा कोऽपि स्त्रीलिंग प्रातिपदिकं पुल्लिंग प्रातिपदिकं? न न न स्त्रीलिंग प्रातिपदिकम् इति न, केवलं स्त्री इति. स्त्री इति प्रातिपदिकं. पुम् इति किं प्रमाणम्? अत्र किं प्रमाणम्? किं प्रमाणम्? अत्र प्रमाणं किम् इत्युक्ते प्रातिपदिकात् इति अधिकारः प्रचलति अत्र. तर्हि अस्मिन् इदानीम् अपत्याधिकार प्रकरणे प्रातिपदिकानि पठितानि सन्ति. प्रातिपदिकस्य अर्थः न गृह्यते अस्माभिः, अत्र साक्षात् प्रातिपदिकं गृह्यते. तर्हि स्त्री इति शब्दात् अस्माभिः स्त्रीलिंग शब्दः न ग्राह्यः, साक्षात् स्त्री इति शब्दः ग्राह्यः. अस्तु अस्तु. अवगतम्? किमर्थम् इति चेत् नाम
तद्धितप्रकरणे कौमुद्यां तत्सूत्रं न दर्शितं यतोहि तत्सूत्रं पूर्वमेव अन्यस्मिन् प्रकरणे न दर्शितं ग्रन्थकारेण। सूत्रं वर्तते ज्ञाप्रातिपदिकात्। चतुर्थाध्यायस्य प्रथमपादस्य प्रथमं सूत्रमस्ति तत्। तत्सूत्रमारभ्य पंचमाध्यायस्य समाप्तिपर्यन्तं ये प्रत्ययाः विहिताः ते ण्यन्तात् भवन्ति, आबन्तात् भवन्ति, प्रातिपदिकात् भवन्ति। अवगतम्? को भवान् किं नामधेयः? यशोवर्धन। समीचीनं समीचीनं। तर्हि स्त्री इति स्त्रीलिङ्गशब्दः इति न, स्त्री इति प्रातिपदिकम्। अस्तु अस्तु। साक्षात् शब्दः स्वीक्रियते। यथा भवता उक्तम् अत्र प्राग् दिव्यतो अण् तस्यापि अधिकारः अस्ति, परन्तु स्त्री पुंस इति शब्दयोः कृते अपवादं भवति, तत्र नयस् नय इति भवति। मम अत्र एकः आसीत् पूर्वं विद्यार्थी अस्माकं विश्वविद्यालये, तस्यापि उच्चारणं भवादृशमेव। भवान् महाराष्ट्रीयः स्यात्। आमाम्, स्पष्टं ज्ञायते। अहं तु उच्चारणं श्रुत्वा जानामि कः कुत्रत्यः अस्ति। अस्तु, एवं वा? सोऽपि जिज्ञासुः आसीत्। सः मम प्रियः अपि आसीत् किञ्चित्, यतोहि तस्सः प्रश्नान् बहु करोति स्म एव। भवतु सः आसीत्। सः इदानीम् अध्यापकः संवृत्तः महाराष्ट्रे कुत्रापि, सर्वकार संस्थायां कुत्रापि, नाम तत्र सर्वकारीय कलाशाला भवन्ति, तत्र नियुक्तः अस्ति सः। जी अत्र यशोवर्धन महोदयस्य अस्माकम् अध्यापकः एव। कथं वदतु महोदय। किमपि नास्ति, कदाचित् विजया महोदय पाठयामि तत्र। अस्तु अस्तु, समीचीनं। न इदानीं मया प्रथमपाठे उक्तं खलु, पाठस्य श्रवणात् परं भवद्भिः चर्चा करणीया। चर्चा क्रियते चेत् पाठः दृढः भवति। अवगतं? समीचीनं समीचीनं। चतुर्भिः प्रकारैर्विद्योपयुक्ता भवति, आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन। प्रवचनमपि करणीयम् अधीतस्य विषयस्य। प्रवचनं नाम अध्यापनम् इत्यर्थः। भवतु, समीचीनं। भवान् किं कुरुते? अहं महोदय TCS रिसर्च मध्ये साइंटिस्ट अस्मि, अत्र बेंगलुरु मध्ये। अस्तु अस्तु। TCS इत्युक्ते टाटा कंसल्टेंसी सर्विसेस्। भवतु समीचीनं। तर्हि चर्चा करणीया, समीचीनमेव। भवतु। तर्हि अग्रे सूत्रार्थः अवगतः इदानीं भवद्भिः? सूत्रार्थे कोऽपि क्लेशः नास्ति। पृच्छतु। किम्? कापि किमपि प्रष्टुम् इयेष? नास्ति? भवतु, गच्छामः अग्रे। एकवारं सामान्यमर्थं पश्यामः सूत्रस्य। प्रथमावृत्तिः इति ग्रन्थे दत्तम् अर्थं पश्यामः। भवनात् धान्यानां भवने इत्येतस्मात् प्राक् ये अर्थाः विहिताः तेषु स्त्री पुंस इत्येताभ्यां शब्दाभ्यां यथासंख्यं नैस्नयौ प्रत्ययौ भवतः। पश्यन्तु, भवतां प्रश्नस्य समाधानम् अत्र स्पष्टमस्ति। इतोपि भवनात् शब्देन धान्यानां भवने इति उपलक्ष्यते। उपलक्ष्यते नाम तस्य उपलक्षणं संकेतः क्रियते इत्यर्थः। उदाहरणं, स्त्रीषु भवं स्त्रैणम्, एवं पौंस्नम्, स्त्रीभ्यो हितं स्त्रैणम्, पुंभ्यः हितं पौंस्नम्। एवम्। इदानीं प्रक्रियां पश्यामः। प्रक्रिया का अस्ति? उपलक्ष्यते नाम उदाहरणरूपेण उच्यते इत्यर्थः। उदाहरणरूपेण, उपलक्षणं नाम संकेतकम् इत्यर्थः। अस्तु, धन्यवादः। उपलक्ष्यते नाम संकेत्यते। Is that a synonym for udahana?
न उपलक्षणं नाम संकेतकम् इत्यर्थः, उदाहरणं न, संकेतकम् इत्यर्थः। ओके ओके इंडिकेटर इति चिन्तयतु। ओके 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 उपलक्ष्यते। उदाहरणं स्त्रीषु भवं स्त्रैणं पौंसनं, स्त्रीभ्यो हितं स्त्रैणं पश्यन्तु, स्त्रीभ्यो हितं तस्मै हितम् इति सूत्रम् अस्ति, एकम् अर्थबोधकं सूत्रम्। इदमपि सूत्रं धान्यानां भवने क्षेत्रे कहि इति सूत्रात् पूर्वम् अस्ति। तर्हि तस्मिन् अर्थेपि इमौ प्रत्ययो प्रवर्तेते, आभ्यां प्रातिपदिकाभ्यां। किन्तु वत्यर्थे तु न, वत्यर्थे तु वति प्रत्ययः एव भवति। तेन तुल्यम् इत्यर्थे तु वति प्रत्ययः एव भवति इति कौमुद्याम् उक्तं। भवतु। इदानीं प्रक्रियां पश्यन्तु। स्त्री इति प्रातिपदिकं नै प्रत्ययः। अर्थं यं कमपि स्वीकुर्वन्तु भवन्तः, भवताम् इच्छा। स्त्रियाः अपत्यम् इति विवक्षितं चेत् इदानीं स्त्रियाः अपत्यम् इति कथं भवति भोः, द्वयोः भवति खलु अपत्यम् इति चेत् इदानीं क्वचित् विवादः अस्ति इति चिन्तयामः। इदानीं विवादः भवति खलु, अनन्तरं विवादात् परं सम्बन्धविच्छेदमपि कुर्वन्ति जनाः। तर्हि तस्मिन् समये पुत्रः वा पुत्री वा मम भवेत् वा तस्य भवेत् वा इति विचारः भवति खलु। तर्हि इदानीं तद्रीत्या चिन्तयामश्चेत् एवं वक्तुं शक्यते, स्त्रियाः अपत्यम्। स्त्री इति प्रातिपदिकं, स्त्रियाः अपत्यम् इति लौकिकविग्रहवाक्यम्। तर्हि अलौकिकविग्रहवाक्यं किं भवति? स्त्री ङस् नै। कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा, सुपोधातु प्रातिपदिको इति सुब्लुक्। किं जातम् इदानीं? सुपोधात् प्रातिपदिक सुब्लुक्। किं जातम् इदानीं? स्त्री नै। नै नै प्रत्ययस्य यकारस्य इत्संज्ञा केन सूत्रेण वदन्तु? हलन्त्यम् अतः तत् सूत्रं न लिखितम् अत्र। सामान्य सूत्राणि पुनः पुनः न लिख्यन्ते अत्र। हलन्त्यम् इति सूत्रेण इत्संज्ञा। किमर्थं व्याख्यां कुर्वन्तु। हलन्त्यम् इति सूत्रेण इत्संज्ञा कथं वदन्तु? पदान्ते वा, उपदेशे वा? उपदेशे अन्ते उपदेशे अन्त्यं हल् स्यात्। उपदेशः इत्युक्ते आद्योच्चारणं भवतु। आद्योच्चारणं नाम सूत्रे प्रप्रथमतया यथा पठितं तथा। तर्हि सूत्रे नै इत्येव पठितम्, अतः नै इति उपदेशः। उपदेशे अन्त्यं हल् वर्तते ञ, तस्य इत्संज्ञा, तस्य लोपः जातः। किं रूपं जातं तर्हि? स्त्री न, नै प्रत्ययः इत् वर्तते, तद्धितः अस्ति। पश्यन्तु, नै प्रत्ययः इत् वर्तते। इत् नाम यु इत्यस्य सह इत्। तर्हि नै प्रत्ययः इत् अपि वर्तते, तद्धितः अपि अस्ति। तर्हि इदानीं सूत्रार्थः एवं भवति। सूत्रार्थः न, तद्धितेष्वचामादेः, तद्धिते इति परे यः तद्धित प्रत्ययः इत् वर्तते, इत् नाम यु इत्यस्य सह इत्। अरे कः अस्ति भोः? सन्देशं टङ्कते कश्चित्? Someone is typing message. इदानीं नास्ति खलु, सौण्ड् इदानीं नास्ति। भवतु। तर्हि एतावता यकारस्य नै प्रत्ययः इत् अस्ति, तद्धितः अस्ति इति कृत्वा तद्धितेष्वचामादेः इति सूत्रेण आद्यचः ईकारस्य वृद्धि। स्त्री इत्यत्र आदिः अच् कः वर्तते? ईकारः। इदानीं भवतां मनसि प्रश्नः स्यात्, भोः ईकारः आदिः अच् कथम् अस्ति? आदौ नास्ति खलु। What is the definition of adi and what is the definition of anta?
पूर्वं परं यस्मात् पूर्वं नास्ति परम् अस्ति सः आदिः, यस्मात् परं नास्ति पूर्वम् अस्ति सः अन्तः। किं सम्यक् अस्ति परिभाषा? आम् डेफिनिशन कथं समीचीनं, समीचीना परिभाषा वर्तते। पुनरेकवारं यस्मात् पूर्वं नास्ति परम अस्ति सः आदिः, जिससे पहले कुछ नहीं है किंतु जिसके बाद में है वो आदि है। यस्मात् पूर्वं नास्ति परम अस्ति सः आदिः। अवगतम्? अन्तः इत्युक्ते, अन्तः इत्युक्ते यस्मात् पूर्वम अस्ति परम नास्ति, जिससे पहले तो कुछ है किंतु बाद में कुछ नहीं है। अवगतम्? तर्हि इदानीं तद्धितेष्वचामादे इति सूत्रं किं वदति? तद्धिते इति णिति परे अचामादे रचः वृद्धिः स्यात्। तर्हि स्त्री इत्यत्र ईकारः आदिः नास्ति खलु, तर्हि तस्य वृद्धिः कथं भविष्यति इति भवतां मनसि प्रश्नः जायेत। मे बी प्रश्नः जायेत, जातो वा न वा इति अन्यः विषयः। न जायते एव। मया उद्भावितः इदानीं भवतु। न जातः एव। न भोः, इदानीं मया उद्भावितः अनन्तरं जातः। भवतु। तर्हि इदानीम् अस्य प्रश्नस्य समाधानं किम् इति चेत् एकम् उदाहरणं वदामि, पश्यन्तु। लोके कस्यचित् एकः पुत्रः वर्तते, एक एव पुत्रः। तदानीं गृहे कश्चित् आगच्छति अतिथिः। अतिथिः किं पृच्छति? आतिथेयम् इति चेत् भवतां ज्येष्ठपुत्रः कः? तदानीं सः वदति अयमेव मे ज्येष्ठः। भवतां कनिष्ठपुत्रः कः इति चेत् सः वदति अयमेव मे कनिष्ठः। अवगतम्? एकं पुत्रम्। एकस्यैव पुत्रस्य ज्येष्ठत्व कनिष्ठत्व व्यवहारः। यथा एकस्मिन्नपि पुत्रे ज्येष्ठत्व व्यवहारः कनिष्ठत्व व्यवहारः भवति, तद्वदेव एकस्मिन्नपि आद्यन्त व्यवहारः भवति। न भवति किन्तु आरोप्यते। अत्र आरोपणमेव। अत्र आरोपणं जातं। सूत्रं वर्तते अष्टाध्याय्याम् आद्यन्तवदेकस्मिन्। किं सूत्रमस्ति? आद्यन्तवदेकस्मिन्। एकस्मिन् आद्यन्तवत्। एकः अस्ति चेदपि तत्रैव आदित्वव्यवहारः भविष्यति, अन्तत्वव्यवहारः भविष्यति। अवगतम्? तर्हि स्त्री इदानीम् ईकारः आदिः च वर्तते। अवगतम्? भवतु। तर्हि तद्धितेष्वचामादे इति सूत्रेण आदिवृद्धि। ईकारस्य वृद्धिः का इति चेत् झटिति वृद्धिरादैच् इति सूत्रम् आगच्छति। आ ऐ औ एतेषां त्रयाणां वर्णानां वृद्धिसंज्ञा भवति इति तत् सूत्रं वदति। भोः, स्थानी वर्तते एकः, आदेशाः सन्ति त्रयः, करणीयः अस्ति एक एव। Then we have to choose. एकस्य चयनं करणीयम्। तच्चयनं स्थानेन्तरतमः इति सूत्रं कारयति। प्रसंगे सति सदृशतमः आदेशः स्यात्। प्रसंगः नाम स्थानम्। ईकारस्य स्थाने खलु करणीयः अस्ति कश्चित्। अतः प्रसंगे सति स्थाने कीदृशः आदेशः भवति इति चेत् सदृशतमः। सदृशतमः। सदृशतमः कः अस्ति येषु त्रिषु? ऐकारः।
ऐकारः कथं स्त्री ईकारः ऐकारः अस्ति now what is the process इकारस्थाने। on which basis you have told this explain that वृद्धिसन्धि न वृद्धिरेचि इति वृद्धिसन्धिना सह कोऽपि सम्बन्धः नास्ति अस्य स्थाने मा- अन्तरतमः खलु स्थानसाम्यम् अस्ति कोऽयं स्थानसाम्यं वर्तते अनेन सम्यक् उक्तं स्थानेन्तरतमः इति सूत्रं किं वदति प्रसंगे सति सदृशतम आदेशः स्यात् that which is most suitable that will be done in that place tarhi what is the criteria on which we can say that this is the most suitable इति चेत् स्थानसाम्यं पश्यामः कस्य स्थाने आदेशः करणीयः अस्ति वृद्धिरूपः आदेशः कस्य स्थाने करणीयः अस्ति ईकारस्य स्थाने करणीयः अस्ति तर्हि ईकारस्य स्थानं किम् अस्ति स्मरन्ति इचु यशानां तालु इदानीम् आ ऐ औ एतेषु त्रिषु वर्णेषु तालुस्थानिकः वर्णः कः अस्ति ऐ एदैतौ कण्ठ तालु यद्यपि तत्र कण्ठः अपि अस्ति किन्तु तालु अस्ति खलु अतः ईकारस्य सदृशतमः ऐकारः वर्तते इति कृत्वा सः भवति अत्र तर्हि किं रूपं जातं भोः किं रूपं जातं स्त्रैना इति रूपं जातं स्त्रैना इति रूपं पूर्णं रूपं सिद्धं वा न महोदय न सिद्धं न सुप्रत्यय नकारस्य णकारः करणीयः अस्ति तदेव दर्शितमस्ति अधस्तात् पश्यन्तु दर्शितमस्ति प्रातिपदिकसंज्ञा स्त्रैना इति जातम् अनन्तरं प्रातिपदिकसंज्ञा कृतद्धितसमासश्च इति सूत्रेण प्रातिपदिकसंज्ञा भविष्यति सुप्रत्ययः आगमिष्यति सुप्रत्ययस्य रुत्वं ससजुषो रुः रु इत्यस्य रा इति शिष्यते उकारस्य इत् संज्ञा उपदेशे अजनुनासिक इत्यस्य लोपः किमवशिष्टं ऋ स्त्रैना ऋ खरवसानयोर्विसर्जनीयः रेफस्य विसर्गादेशः अनन्तरम् अट्कुप्वाङ् नुम्व्यवायेपि इति एकं सूत्रं वर्तते अधः लिखितमस्ति पश्यन्तु प्रातिपदिकसंज्ञायां सुप्रत्यये ऋत्वे विसर्गे अणत्वे च अणत्वे णत्वं नाम णकारादेशः नकारस्य स्थाने णकारः केन सूत्रेण इति चेत् सूत्रं वर्तते अट्कुप्वाङ् नुम्व्यवाये इति सूत्रम् इदं सूत्रं भवद्भिः पठितं कुत्रापि स्मरन्ति वा रामेण तेन सूत्रेण नकारस्य णकारः ह्यः एव पठितं महोदय किं रूपं जातं स्त्रैणः इति रूपं जातम् एवमेव पौंस्नः इति रूपम् अपि भविष्यति तत्रापि उकारस्य स्थाने औकारः वृद्धि किमर्थम् उकारस्य स्थानम् ओष्ठौ आ ऐ औ एषु त्रिषु वर्णेषु ओष्ठस्थानिकः वर्णः वर्तते औ अतः पौंस्नः इति रूपं भविष्यति महोदय एकः प्रश्नः तत्र पौंस्नः मध्ये प्रातिपदिकं पुंस् अस्ति खलु पुंस् अपि च प्रत्ययः अस्ति स्नये तर्हि एकसकारस्य लोपः कथं भवति वदामि न तत् सूत्रम् अस्ति खलु एकं हलो न भोः न सः लोपविषये पृच्छति लोपः भविष्यति झरो झरि सवर्णे इति सूत्रं पश्यतु एकवारं तेन हलो हलः परस्य झर् प्रत्याहारे सकारः अस्ति वा अस्ति खलु अस्ति
तेन सूत्रेण क्रियतां, कापि समस्या नास्ति। प्रश्नः कः अस्ति? प्रश्नः वर्तते, प्रातिपदिकं वर्तते पुंस्, प्रत्ययः वर्तते स्नै, आम्। तर्हि सकारस्य लोपः कथं भविष्यति इति। सकारद्वयम् अस्ति खलु, एकस्य सकारस्य लोपः करणीयः अस्ति। आम्। तेन सूत्रेण कर्तुं शक्यते, चिन्ता नास्ति। तत्र हलः परस्य अस्ति चेत् जर्वर्णस्य विकल्पेन लोपः भवति खलु जि तत्र? विभाषा इति अनुवर्तते खलु। भवतु, चिन्ता नास्ति। न यदा न भविष्यति सकारद्वयं भविष्यति, चिन्ता नास्ति। अवगतम्? अत्र झरोझरि सवर्णे मध्ये हल् परे किमस्ति? हल् परे वर्णः अस्ति, तस्मात् अनन्तरं सवर्णः अस्ति चेत् मध्यवर्णस्य लोपः भवति खलु। तर्हि अत्र सकार सकार नकार इति अस्ति, तर्हि नकार सकारस्य सवर्णः अस्ति वा? दन्त्यं न, इदानीम् अनुस्वारः अस्ति खलु। अनुस्वारः अस्ति, अनुस्वारः हल् रूपेण स्वीक्रियताम्। ओ एवं वा? महाभाष्ये अस्मिन् विषये महती चर्चा अस्ति। एते ये अष्टौ वर्णाः सन्ति, विसर्जनीय जिह्वामूलीयोपध्मानीय अनुस्वार यमाः, अष्टौ वर्णाः, एतेषां कुत्र उपदेशः करणीयः इति चर्चा अस्ति। तत्र पुनः यत्र यत्र प्रयोजनमस्ति तत्र तत्र उपदेशः कर्तुं शक्यते एतेषां प्रत्याहारसूत्रेषु इति निर्णयः कृतः। ओके, अवगतम्? तर्हि इदानीम् अनुस्वारस्य हल् रूपेण ग्रहणं कर्तुं शक्यते, यतोहि हल् रूपेण ग्रहणं क्रियते चेत् प्रयोजनं सिद्ध्यति अस्माकम् अत्र। तर्हि हलः परं झर् वर्तते, सवर्णः झर् परः अस्ति एव, तस्मात्। अस्तु अस्तु, भवतु। विकल्पेन लोपः इत्युक्तं, यदा लोपः न भविष्यति सकारद्वयं भवतु, का समस्या अस्ति? तर्हि एतावता अस्माभिः एकं सूत्रं सम्पूर्णतया पठितं मध्ये। अनन्तरं सूत्रम् आगच्छति द्विगोर्लुगनपत्ये इति सूत्रम्। एतत् विषये पुनः अग्रिमकक्षायाम् अध्येतास्महे। केऽपि प्रश्नाः सन्ति चेत् प्रष्टुं शक्यन्ते। यतोहि इदं सूत्रम् इदानीं पूर्णं न भवति, अत्र बहवः विषयाः सन्ति, विस्तरेण व्याख्यातव्यमस्ति इदम्। महोदय, स्थानसन्दर्भे स्थाने अन्तरतमः इति सूत्रमासीत् वा? अस्तु, धन्यवादः। स्थानेन्तरतमः परिभाषा प्रकरणे वर्तते। इतोपि सूत्रसङ्ख्या तु स्थानेन्द्रतमः 1170। जी, अग्रिमसूत्रं किम् उक्तवान्? तद् अग्रे पश्यन्ति खलु, अत्र पश्यन्तु। द्विगोर्लुगनपत्ये, अग्रे आगमिष्यति तत्। पुनः समासविषये अहम् अद्य प्रक्रियां प्रेषयामि। समासविषये अस्माकम् आसीत् खलु PPTs, तत् प्रेषयामि अद्य। अनन्तरम् एतदेव खलु इदानीम् अद्य वर्गस्य न, अद्यतनस्य अनन्तरं प्रेषयामि, चिन्ता नास्ति। अस्तु अस्तु, एकमेव पठितं खलु अद्य, तत् पुनः प्रेषयामि। नाम भवतु, प्रेषयामि तदपि पश्यन्तु। अद्यैव पठितं खलु, पुनः चर्चा कर्तुं शक्यते तद्विषये। प्रेषयामि, इदमपि प्रेषयामि, पूर्वं समासस्य यत् पठितं तदपि प्रेषयामि। समासविषये
कश्चित् समीचीनः प्रश्नः कृतः आसीत् श्रीनिवास महोदयेन वा केन कृतमासीत् तद् ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण भवति वा ह्रस्वः गोस्त्रीयोरुपसर्जनस्य इति सूत्रेण वा के अस्ति वा सः तर्हि क्वचित् ग्रन्थे मया ह्रस्वो नपुंसके प्रातिपदिकस्य इति दृष्टम् इति उक्तम् किन्तु गोस्त्रीयोरुपसर्जनस्य इति सूत्रेणैव भवति अधिगोपम् इत्यत्र ह्रस्वो नपुंसके प्रातिपदिकस्य यतोहि अधिगोपम् इत्यत्र गोपा इति शब्दः स्त्रीलिङ्गः नास्ति खलु यः शब्दः स्त्रीलिङ्गः नास्ति तस्मिन् विषये ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रं चरितार्थम् చరితార్థం అంటే ఆ సూత్రం వాడబడింది అక్కడ गोस्त्रीयोरुपसर्जनस्य इति सूत्रम् अतिनिद्रं नाम स्त्री प्रत्ययान्ताः ये शब्दाः तत्र चरितार्थम् अस्ति अवगतम् भवतु अधिगोपं मध्ये गोपा प्रातिपदिकम् अस्ति गोपा पुल्लिङ्ग स्त्री प्रत्ययान्त नास्ति नास्ति आकारान्त पुल्लिङ्गपदं वेरी रेर् अस्ति खलु जी न एकम् अन्यं शब्दं वदामि शृण्वन्तु वदतु विश्वं पाति इति विश्वपा आम् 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 विश्वपा सोमं पाति इति सोमपा एवं बहवः शब्दाः सन्ति भोः देवता अपि अस्ति खलु महोदय नास्ति वा न देवता शब्दः स्त्रीलिङ्गे वर्तते श्रीपा अस्ति श्रियं पाति इति श्रीपाः एवं बहवः शब्दाः सन्ति तर्हि गोपा इति शब्दं पुल्लिङ्गे वर्तते तस्य नपुंसकत्वं भविष्यति अव्ययीभावश्च इति सूत्रेण तत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रं चरितार्थम् अवगतम् अन्यत्र तु गोस्त्रीयोरुपसर्जनस्य इति पुनः अन्यदेकं प्रमाणम् अस्ति अत्र यदि ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वः स्यात् सर्वत्रापि अव्ययीभावश्च इति सूत्रेण नपुंसकत्वं कृत्वा तर्हि अतिदिशम् इत्यत्र दिशयोर्मध्ये अपदिशम् इत्यत्र ह्रस्वः गोस्त्रीयोरुपसर्जनस्य इति सूत्रेण किमर्थं दर्शितः कौमुद्याम् तत्रापि ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण कर्तुं शक्यते किल किं भोः परन्तु तत्तु स्त्रीलिङ्गमस्ति खलु अत्र न ये प्रश्नः येन आधारेण कृतः तदाधारेण अपदिशम् इत्यत्रापि अव्ययीभावश्च इति सूत्रेण नपुंसकत्वं जातं तर्हि प्रातिपदिकं नपुंसकं जातं चेत् ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेणैव कर्तुं शक्यते खलु ह्रस्वः कौमुद्यां तु साक्षात् दर्शितं खलु अपदिशम् इत्यत्र ह्रस्वविधानार्थमेव गोस्त्रीयोरुपसर्जनस्य इति सूत्रं दर्शितं कौमुद्यां साक्षात् स्मरन्ति वा किं भोः स्मरन् भवतु हरि ओम् नमस्कारः महोदय नै स्मयोः अर्थः एकः खलु तर्हि कौन सा अर्थः एकः नास्ति प्रत्ययस्य नाम अर्थः एकः इति कया दृष्ट्या पृच्छति भवान् नै स्मै अर्थः इत्युक्ते धान्यानां भवने क्षेत्रे खञ्
इति सूत्रात् पूर्वं पूर्वं ये अर्थाः ते अर्थाः समानः अस्ति उभयोः। तर्हि नै प्रत्यययोजनेन पौंसशब्दः अपि समानरूपं भवति, किमर्थं तत्र स्मै इति पुनः सकारस्य लोपः कृतः इति मम संशयः। नाम अत्र एवं पश्यामः इदानीं कः अस्ति प्रष्टा कः वर्तते? मम नाम नवीनः। समीचीनः प्रश्नः अस्ति। नाम अत्र द्रष्टव्यम् अस्ति किञ्चित्, पुम् इति प्रातिपदिकात् प्रत्ययः प्रवर्तते वा पुंस् इति प्रातिपदिकात् वा? पुंस् इति प्रातिपदिकात्। पुंस्। कथम् उच्यते? कथम् उच्यते? पुंसाभ्यां लिखितमस्ति खलु अत्र? न तत् सः निर्देशस्तु अच् प्रत्ययान्तः निर्देशः अस्ति। स्त्री शब्दस्य पुं शब्देन सह यदा द्वन्द्वसमासः भवति तदानीम् अच् प्रत्ययः अन्ते आगच्छति। अवगतम्? पुम् एतत् भिन्नं प्रातिपदिकं, पुंस् इति भिन्नं प्रातिपदिकम् इति वा? तर्हि तद् विचिन्त्य अहं वदामि। तद्विषये पुंसो सुङ् इत्यादि सूत्राणि सन्ति, तेषां विषये विचारं कृत्वा वदामि। नाम पुंस इत्यस्मादेव भवति इति तत्र वर्तते आग्रहः, किन्तु पश्यामः किम् अस्ति इति। अस्तु, इतोपि कः प्रश्नः? संभावना तु अधिका सा एव वर्तते पुंस इत्यस्मात्। अथापि चिन्तनीयं तद्विषये। पुनः स्मारयन्तु तस्मिन् दिने, अहं समाधानं वदिष्यामि। तावत्पर्यन्तं चिन्तनं भवति तत्। इतोपि परन्तु प्रातिपदिक विभक्ति प्रथमा विभक्ति एकवचनं पुमान् इति भवति खलु जि? पुमान् एव। पुमान् इति भवति। विचारमस्ति। तदेव मया एवम् उक्तं खलु, पुंसेव शब्दः भवति। आम्, सकारान्त पुल्लिङ्गपदम्। पुंस् इत्येव शब्दः। अत एव खलु अनुस्वारः हल् वर्णत्वेन गृहीतः, तस्मात् परस्य सकारस्य लोपः कृतः विकल्पेन। तर्हि पुम् इति किमपि प्रातिपदिकं नास्ति खलु? नाम उणादिकोशदृष्ट्या नाम पुंस् इत्यत्रापि कश्चित् प्रत्ययः जातः अस्ति। अवगतम्? उणादिकोशः इति कश्चित् ग्रन्थः अस्ति। तत्र पुम् इति शब्दात् असुन्न वा असुङ् कश्चित् अन्यः प्रत्ययः भवति, तदनन्तरं पुंस् इति रूपं भवति। अवगतम्? अथवा अन्यः धातुर्वा भवति तत्र। यथा वयं चिन्तयामः गो इति प्रातिपदिकम्, किन्तु गो इति प्रातिपदिकमपि गमधातोः सिद्धः अस्ति। गमधातोः डो इति प्रत्ययः भवति, गो इति रूपं सिद्ध्यति। उणादिशब्दाः सन्ति तादृशाः, ये इतोपि सूक्ष्मतरं नयन्ति अस्मान्। वयं किं चिन्तयामः? गो इति प्रातिपदिकम्, किन्तु उणादिकोशः किं वदति इति चेत् गो इति प्रातिपदिकं कथं निर्मितं तस्यापि प्रक्रियां वदति इतोपि अन्तः गत्वा। गो इति प्रातिपदिकं गमधातोः सिद्धं वर्तते। गमधातोः डो इति प्रत्ययः क्रियते। डो इति प्रत्ययः डित् वर्तते, डित्यभस्यापि टेर् लोपः। गम् इत्यत्र टिभागः वर्तते, अम् तस्य लोपः।
दो इत्यस्य ओ गो इति रूपं जातं तद्वत् पुंस् इति यत् प्रातिपदिकम् अस्ति अस्यापि निर्माणं कथं जातम् इति उणादिकोशे द्रष्टव्यं भवति। अवगतम्? आम्। उणादिकोशः भवतः समीपे अस्ति वा जि? उणादिकोशः वैजयन्ती अस्ति, अमरकोशः अस्ति। उणादिकोशः अष्टाध्यायी.com मध्ये अस्ति न न न, एतत् अन्यविषयम्। एतत् उणादिविषये अस्ति, परन्तु उणादिकोशः नास्ति अत्र। उणादिकोशः, वैजयन्तिकोशः, अमरकोशः एतत् भिन्नविषयं खलु जि? भवतः समीपे अस्ति चेत् एतत् पुंस् विषये अस्ति चेत् एतत् फोटो किञ्चित् प्रेषयतु जि। सम्यक् अस्ति एतत् विषये। इतोपि नाम पौंस्नः इत्यत्र एवं संभावना दृष्टा अस्माभिः। संभावना नाम एवं प्रक्रिया उक्ता। अत्र अन्यापि प्रक्रिया दृश्यते मया इदानीम्। अत्र अयं किं वदति, स्वादिषु इति पदत्वात् संयोगान्तलोपः आदिवृद्धिः। तर्हि एवं क्रियतां भोः। अत्र पुंस शब्दात् स्नै प्रत्ययः स्वादिषु आगच्छति। पुंस शब्द स्नै प्रत्ययः स्वादिषु आगच्छति। स्वादिष्व सर्वनाम स्थाने इति एकं सूत्रं पठितं वा भवद्भिः पूर्वम्? आम्। तर्हि तेन सूत्रेण पदसंज्ञां कुर्मः। कस्य? पुंस् इत्यस्य। पदसंज्ञा क्रियते चेत् संयोगान्तस्य संयोगान्तलोपः भविष्यति। तत्रैव सकारस्य लोपः भवति। नाम संयोगान्तस्य लोपः इति सूत्रं पदसंज्ञायां सत्यां खलु प्रवर्तते। तर्हि पदसंज्ञां करिष्यामः स्वादिष्व सर्वनाम स्थाने इति सूत्रेण। भवतु। एवमपि प्रक्रिया, एवमेव प्रक्रिया स्यात्। अतः अत्र एवं प्रक्रिया दत्ता अस्ति। महोदय, एकः प्रश्नः अस्ति। पुंस् धातु अस्ति खलु? न, पुंस् इति प्रातिपदिकं। प्रातिपदिकसंज्ञा कथं? किम्? No. Puman. Dhatu, but Puman is Pums. धातु खलु, धातु प्रथम विभक्ति। पुमान् इत्यत्र पुंस् इति प्रातिपदिकं भवति खलु? Okay. Wait. Astava dhatura pratyaya. Is that the sutra we use for pratipadika sanya here? Kim? Pratipadika sanya. Kim sutrena? Kutra? Pratipadika sanya. कुत्र भोः? पुंस्। पुंस् इत्यस्य प्रातिपदिक संज्ञा अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण। तर्हि भवतु। मया काचित् प्रक्रिया ऊहिता नाम व्याकरणशास्त्रदृष्ट्या मया काचित् प्रक्रिया ऊहिता महाभाष्यस्य साहाय्येन। किन्तु अत्र टीकाकाराः अन्यादृशीं प्रक्रियां वदन्ति। भवतु। किन्तु मया या प्रक्रिया उक्ता तद्विषयेपि चिन्तनं कर्तुं शक्यते, तथा भवति वा इति। कर्तुं शक्यते, तथा कापि चिन्ता नास्ति। किन्तु ऊहिता इति विशेषणपदं खलु? ऊहिता ऊहितं ऊहितं नाम ऐ हैव गेस्ड गेस। न मम प्रश्नः ऊहिता इति ऊहिता ऊहितम् ऊहितः इति विशेषणपदं वा? मया ऊहितम् एव तत्र आगन्तव्यं खलु? मया ऊहितं
मया प्रक्रिया ऊहिता। वह धातोः क्तः प्रत्ययान्तं रूपम्। प्रक्रिया ऊहिता। प्रक्रिया एतत् प्रक्रिया इति पदेन ऊहिता इति आगच्छति, स्त्रीलिङ्गपदं। भवतु। तर्हि मया या प्रक्रिया ऊहिता अस्ति सापि समीचीना एव भवितुमर्हति, चिन्ता नास्ति। किन्तु अनन्तरं भवद्भिः पुनः पुनः प्रश्ने कृते मया दृष्टं क्वचित् तत्र एवं प्रक्रिया दत्ता अस्ति, एवं भवतु। का प्रक्रिया दत्ता इति चेत् स्वादिष्व सर्वनामस्थाने इति सूत्रेण पदसंज्ञा कृता, पदसंज्ञां कृत्वा पुनः संयोगान्तस्य लोपः इति सूत्रेण सकारस्य लोपः कृतः अस्ति। भवतु, सापि प्रक्रिया भवितुमर्हति। अर्हति किं, प्रक्रिया सा एव दर्शिता अस्ति, मया या प्रक्रिया उक्ता सापि भवितुमर्हति, चिन्ता नास्ति। तत्र संयोगान्तस्य लोपः पूर्वं तद्धिते श्वचामादेः एतत् पूर्वेण आदि वृद्धिः भवति खलु एतत् सूत्रेण। केन सूत्रेण? तद्धिते श्वचामादेः एतत् आदिवृद्धिः भवति पौंस् इति, अनन्तरमेव संयोगान्तस्य लोपः इति सूत्रेण सकारस्य लोपः भूत्वा अनन्तरं मोनुस्वारः इति सूत्रेण अनुस्वारः आगच्छति, अनन्तरं पौंस् न। भवतु भवतु, भवतु तथा। कुत्र वर्तते इयं प्रक्रिया? अष्टाध्यायी.com मध्ये। अष्टाध्यायी.com, भवतु भवतु। आम् जी। तर्हि अष्टाध्यायी नाम अहं न इतः न प्रेषयामि चेत् भवन्तः .com मध्ये पश्यन्तु। न भवतः प्रक्रिया एव बहु समीचीनम् आसीत्, एतत् प्रक्रिया बहु समीचीनम्, अतः अहं पृच्छन् अस्मि प्रेषयतु प्रेषयतु इति। बहु सम्यक् अस्ति।